ओम श्री गणेशाय नमः। अथ श्री नारायण कवचम। यया गुप्तः सहस्राक्षः सवाहा नृपुसैनिकान् क्रीडन्निर्विनिर्जित्य त्रिलोक्या बुभुजे श्रियम् भगवस्तन्ममाख्याहि वर्म नारायणात्मकम् यथा ततागिनः शत्रून् येन गुप्तो जयन् मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यम वर्माः तदिहे कौमनाः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्निहितभय आगते पादयोर्जानुनोरूर्वो रुद्रे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणागेति विपर्ययमथापि वा करण्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्टपरवसु न्यसेद्हृदयोऽंकारं विकारमनुमूर्धनि षकारं तो भ्रुवोर्मध्येणकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेर्बुधः सविसर्गं फटन्तम तत् सर्वदिक्षो विनिर्दिशेत्। आत्मानं परममध्याये ध्येयं षट्शक्तिभिर्युतम् विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यानं सर्वरक्ष्यां न्यस्ताङ्घ्रिपद्मः पदकेन्द्रपृष्ठे दरारिचरमासिकदेषु चाप पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायां नृसिंहो सूर्योऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वशोमात्मनियज्ञकल्पः स्वदिष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वदविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान्नारायणः पातु नरश्च हाशात् दत्तत्वयोगाधतु योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाध्यैशीर्षा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिरमान् निर्यादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्यात् द्वन्द्वाद्भयादृषभो निर्जितात्मा यज्ञश्च लोकादवदाञ्चनान्तात् बालो गणात् क्रोधवशादहीन्द्रः द्वयपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रभातो धर्मावरायो कृतावतारः मां केशवो गदया प्रातरभ्याद् गोविन्दः आशङ्गममात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवो प्राह्ने मदोहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृजिकेर्ष उदार्तरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्तग्ध्यदन्तग्ध्यऋषेण्यमाशु कक्ष्यं यथावात सखो हुताशः गदे शनिस्पर्श निवस्फुलिङ्गे निस्पिण्ढि निस्पिण्डजितप्रियासि कूष्माण्डवेनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमतप्रेतमात्री पिशाच विप्रग्रहो घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरिर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्य मीषप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं छन्दचन्द्रछादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्योद्भूतिकेभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रियान्तु संक्षेमसद्यो येनः श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राण पातु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः शतसच्चयत् सत्येनानिनः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्तादन्तर्भिर्भगवान् नारसिंहः
प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विशेष्यञ्जसागेन दंशितो सूर्योथपान् एतद्धार्यमाणस्तो यं यं पश्यति चक्षुषा पदावासं स्पर्शेत् सद्यः साद्वशात्स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्सुगृहादभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमर्धन्मनि तस्योपरि विमानेन गन्धर्वोपतिरेकदा ययो चित्ररथस्त्रीर्भिर्मृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सयुमानो ह्यवाक्षिराः सवालकिल्यवचनादि तस्थेन्यादागिविस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धामसमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चादृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य सुरान् श्रीमहामृत्युञ्जय कवचं भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तौ प्रीत्या वरानने तथामि परमं तत्त्वं न दातव्यं दुरात्मने ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता ओम बीजं जों शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः ओम चंद्रमंडलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे ओम हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवता नेत्रे कपर्दीमेवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वो मे मार्शासनः शर्वः पातु तानाभिं शूलीपृष्ठं ममावतु शिश्रनं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिमकालान्तकः पाया दूरो मेऽन्धकघातकः जागरूको वताज्ञानो जङ्घे मे कालभैरवः गुल्पोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकर्णौ दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायाद्दाग्नेयामग्निलोचनः नैऋत्यां शम्बरभ्यानां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रमथनः पाताले परमेश्वरः दक्षदिक्षु सदा पातो महामृत्युञ्जयश्च मां रणे राजकुले द्योते विषमे प्राणसंशये पायाद् ओं जों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ओं जों सह हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदेवतं य इदं च पठेन मन्त्रे कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकास्याष्टसिद्धयः रणे धृत्वा चरेद्दुद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभगे महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु
गोप्यं सिद्धिप्रदम गुह्यम गोपनीयम स्वयोनिव व्यासकृतं श्रीपितृस्तोत्रम् जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च श्वशा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचित् दृष्टो न तस्य कश्चित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तेब्रं विषं दहति यं सुतं जपादि विफलं तत्र दग्धशिप्तुप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तो पितरं यस्तु कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयः शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपदमोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रेताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखदाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होम जपादीयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्राणमस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वयज्ञादिवचितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्राविधायेव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति यया गुप्तः सहस्राक्ष्यः सवाः नृपुसैनिकान् क्रीडन्निर्विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा तथागिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहेकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्निहितभय आगते पादयोर्जानुनोरोर्वो रुद्रे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणागेति विपर्ययमथापि वा कर्ण्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्तमङ्गुल्यङ्गुष्टपरवसु न्यसेद्हृदयोऽंकारं विकारमनुमूर्धनि षकारं तो भ्रुवोर्मध्येणकारं शिखया दिशेत् वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेर्बुधः सविसर्गं फटन्तम तत् सर्वदिक्षु विनिर्दिशेत् आत्मानं परममध्याये ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान् मम सर्वरक्ष्यां न्यस्ताङ्घ्रिपद्मः पदकेन्द्रपृष्ठे दरारिचरमासि गदेषु चाप पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायां नृसिंहो सूर्योऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्पशोमाद्मनियज्ञकल्पः स्वदिष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटेष्वतविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हाशात्
दत्तत्वयोगाधत योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतुकामदेवाध्यैशीर्षा मां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिरमान् निर्यादशेषात् धन्वन्तरिर्भगवान् पात्वपथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवदाञ्चनान्तात् बालो गणात् क्रोधवशादहीन्द्रः द्वयपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रभातो धर्मावरायो कृतावतारः मां केशवो गदया प्रातरभ्यात् गोविन्दः आशङ्गममात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यं दिने विष्णुररीन्द्रपाणिः देवो प्राह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृजिकेर्ष उदार्तरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्ध्यदन्तग्ध्यऋषेण्यमाशु कक्ष्यं यथावात सखो हुताशः गदे शनिस्पर्श निवस्फुलिङ्गे निस्पिण्ढि निस्पिण्डजितप्रियासि कूष्माण्डवेनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमतप्रेतमात्री पिशाच विप्रग्रहो घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरिर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्य मीषप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं छन्दचन्द्रछादै द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं गृहेभ्योद्भूतिकेभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रिभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रियान्तु संक्षेमसद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राण पातु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः शतसच्चयत् सत्येनानिनः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्तादन्तर्भिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विशेष्यञ्जसा येन दंशितो सूर्योथपान् एतद्धार्यमाणस्तो यं यं पश्यति चक्षुषा पदावासंस्पर्शेत् सद्यः साद्वशात्स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्सुगृहादभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमर्धन्मनीं तस्योपरि विमानेन गन्धर्वोऽवतरेकदा ययो चित्ररथस्त्रीर्भिर्मृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सयुमानो युवाक्षिराः सवालकिल्यवचनादि तस्थेन्यादागिविस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धामसमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चादृतः तम नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्यामृते सुरान् श्रीमहामृत्युञ्जय कवचं भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तौ प्रीत्या वरानने तथामि परमं तत्त्वं न दातव्यं दुरात्मने ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरवर्षिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता ओम बीजं जों शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः ओम चंद्रमंडलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे
ओम हं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दीमेऽवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वो मे मार्शासनः शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्रं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिमकालान्तकः पाया दूरो मेन्धकघातकः जागरूको वताज्ञानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणौ दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायाद्दाग्नेयामग्निलोचनः नैऋत्यां शम्बरव्यानां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रथमतनः पाताले परमेश्वरः दक्षदिक्षो सदा पातो महामृत्युञ्जयश्च मां रणे राजकुले द्योते विषमे प्राणसंशये पायाद् ॐ जुं महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ॐ जुं सह हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम् सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदेवतं य इदं च पठेन मन्त्रे कवचं वार्चयेत्ततः तस्य हस्ते महादेवी त्र्यम्बकास्याष्टसिद्धयः रणे धृत्वा चरेद्दुद्धं हत्वा शत्रून् जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभगे महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव व्यासकृतं श्रीपितृस्तोत्रं जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च श्वशा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरिप्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचिद्दृष्टो न तस्य कश्चित् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तेब्रं विषं दहति यं सुतं जपादि विपनं तत्र दग्धशिप्तुप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तो पितरं यस्तु कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयः शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपदमोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रेताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होम जपादीयस्य दर्शनं
महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्राणमस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः। प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वयज्ञादिवचितम्। नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्राविधायेव प्रायश्चित्तं सुखी भवेत्। पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति। यया गुप्तः सहस्राक्षः सवाह नृपुसैनिकान् क्रीडन्निर्विनिर्जित्य त्रिलोक्या बुभुजे श्रियं। भगवस्तन्ममाख्याहि वर्म नारायणात्मकम् यथा तथागिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु। विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्निहितभय आगते पादयोर्जानुनोरोर्वो रुद्रे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणागेति पर्यायमथापि वा करण्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेद्हृदयोऽंकारं विकारमनुमूर्धनि षकारं तो भ्रुवोर्मध्येणकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेर्बुधः सविसर्गं फटन्तम तत् सर्वदिक्षो विनिर्दिशेत्। आत्मानं परमध्याये ध्येयं षट्शक्तिभिर्युतं विद्या तेजस्तपो मूर्तिमिमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्ष्यां न्यस्ताङ्घ्रिपद्मः पतकेन्द्रपृष्ठे दरारिचरमासिकदेषु चाप पाशां दधानोष्टगुणोष्टबाहुः। जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायां नृसिंहो सूर्योऽथ पारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वशोमाध्वनियज्ञकल्पः स्वदिष्ट्रयोन्नीतधरो वराहः। रामोद्रिकूटेष्वतविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान् नारायणः पातु नरश्च हाशात्। दत्तत्वयोगाधत योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाध्यैशीर्षा मां पथिदेव हेलनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिरमान् निर्यादशेषात्। धन्वन्तरिर्भगवान् पात्तु पथ्यात् द्वन्द्वाद् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवदाञ्चनान्तात् बालो गणात् क्रोधवशादहीन्द्रः। द्वयपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रमातो धर्मावरायो कृतावतारः। मां केशवो गदया प्रातरभ्यात् गोविन्दः आशङ्गममात्तवेणुः। नारायणः प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः। देवो प्राह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां। दोषे हृजिकेर्ष उदार्तरात्रे निशीथ एकोऽवतु पद्मनाभः। श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः। दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः। चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्दग्ध्यदन्तग्ध्यऋषेण्यमाशु कक्ष्यं यथावात सखो हुताशः। गदे शनिस्पर्श निवस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढजितप्रियासि कूष्माण्डवेनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन्। त्वं यातु धानप्रमतप्रेतमात्री पिशाच विप्रग्रहो घोरदृष्टीन्। दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन्। त्वमतिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं छन्दचन्द्रछादै द्विषामघोनां हरपापचक्षुषां। यन्नो भयं गृहेभ्योद्भूतिकेभ्यो नृभ्य एव च सरीसृपेभ्यो दष्ट्रिभ्यो भूतेभ्यो होभ्य एव च। सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रियान्तु संक्षेमसद्यो येन श्रेयः प्रतीपकाः। गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः। सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः
बुद्धीन्द्रियमनः प्राण पातु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः शतसच्चयत् सत्येनानिनः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्म नारायणात्मकम् विशेष्यञ्जसागेन दंशितो सूर्योथपान् एतद्धार्यमाणस्तु यं यं पश्यति चक्षुषा पदावा संस्पर्शेत् सद्यः साद्वशात्सु विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्सुगृहादभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमर्धन्मनीं तस्योपरि विमानेन गन्धर्वोऽवतरेकदा ययो चित्ररथस्त्रीर्भिर्मृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सयुमानो ह्यवाक्षिराः सवालकिल्यवचनादि तस्थेन्यादाय विस्मितः प्रास्य प्राच्ये सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चादृतः तम नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् श्रीमहामृत्युञ्जय कवचं भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तौ प्रीत्या वरानने तथामि परमं तत्त्वं न दातव्यं दुरात्मने ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरव ऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता ओम बीजं जों शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः ओम चंद्रमंडलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम ओम श्रीं शिवो ललाटं मे ओम हौं भ्रुवौ सदाशिवः नीलकण्ठोऽवतान्नेत्रे कपर्दे मे वताच्छुति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः हनुं मे हाटकेशनो मुखं बटुकभैरवः कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम कुक्षिं कुबेरवरदः पार्श्वो मे मार्शासनः शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु शिश्रं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः कटिमकालान्तकः पायादूरो मेन्धकघातकः जागरूको वताज्ञानो जङ्घे मे कालभैरवः गुल्फोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु पादादिमूर्धपर्यन्तमघोरः पातु मे सदा शिरसः पादपर्यन्तं सद्यो जातो ममावतु रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः पूर्वे बलविकरणौ दक्षिणे कालशासनः पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः ऐशान्यामीश्वरः पायाद्दाग्नेयामग्निलोचनः नैऋत्यां शम्बरव्यानां वायव्यां वायुवाहनः ऊर्ध्वे बलप्रथमतनः पाताले परमेश्वरः दक्षदिक्षु सदा पातो महामृत्युञ्जयश्च मां रणे राजकुले द्योते विषमे प्राणसंशये पायाद् ओं जों महारुद्रो देवदेवो दशाक्षरः प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु सायं सर्वेश्वरः पातु निशायां नित्यचेतनः अर्धरात्रे महादेवो निशान्ते मां महोमयः सर्वदा सर्वतः पातु ओं जुं सह हौं मृत्युञ्जयः इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभं सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदेवतं य इदं च पठेन मन्त्रे कवचं वार्चयेत् ततः
तस्य हस्ते महादेवी त्र्यम्बकास्याष्टसिद्धयः रणे धृत्वा चरेदुद्धम् हत्वा शत्रूञ्जयं लभेत् जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः महाभगे महारोगे महामारी भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव व्यासकृतं श्रीपितृस्तोत्रम् जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च श्वशा गुरुजनः स्मृताः पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवताः पिता यस्य क्वचित् दृष्टो न तस्य कश्चित् गतिः जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित् करोति सर्वदेवेशं पितरं चानुतप्ययः अनुतापः पितुस्तेब्रं विषं दहति यं सुतं जपादि विफलं तत्र दग्धशिप्तुप्तबीजवत् पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनानुमतोऽप्येवं कुर्वन्नेवावसीदति यतनात्तो पितरं यस्तु कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयः शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितम् नाभिपदमोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रेताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होम जपादीयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्राणमस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वयज्ञादिवचितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्राविधायेव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति यया गुप्तः सहस्राक्ष्यः सवाहा नृपुसैनिकान् क्रीडन्निर्विनिर्जित्य त्रिलोक्या बुभुजे श्रियं भगवस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ततागिनः शत्रून् येन गुप्तो जयन्मृधे श्रीशुक उवाच वृतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनः शृणु विश्वरूप उवाच धौताङ्घ्रिपाणिराचम्य सपवित्र उदङ्मुखः कृतश्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः नारायणमयं वर्म सन्निहितभय आगते पादयोर्जानुनोरोर्वो रुद्रे हृद्यथोरसि मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विज्ञसेत् ॐ नमो नारायणागेति विपर्ययमथापि वा कर्ण्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणवादीयकारान्त मङ्गुल्यङ्गुष्टपर्वसु न्यसेद्हृदयोऽङ्कारं विकारमनुमूर्धनि षकारं तो भ्रुवोर्मध्ये णकारं शिखया दिशेत् वेकारं नेत्र्योर्युञ्जान्नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेर्बुधः सविसर्गं फटन्तम तत् सर्वदिक्षो विनिर्दिशेत् आत्मानं परमध्याये ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिमिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यानं सर्वरक्ष्यां न्यस्ताङ्घ्रिपद्मः पतकेन्द्रपृष्ठे दरारिचरमासिकदेषु चाप
पाशां दधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात् स्थलेषु मायावटु वामनोऽभ्यात् त्रिविक्रमः खेवतु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायां नृसिंहो सूर्योऽथ पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्यपतश्च गर्भाः रक्षत्वशोमाद्वनियज्ञकल्पः स्वदिष्ट्रयोन्नीतधरो वराहः रामोद्रिकूटे स्वदविप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मान् मामुग्रधर्मादखिलात् प्रमादान्नारायणः पातु नरश्च हाशात् दत्तत्वयोगाधत योगनाथः पायात् गुणेशः कपिलः कर्मबन्धात् सनत्कुमारो वतु कामदेवाध्यैशीर्षामां पथिदेवहेलनात् देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिरमान् निर्यादशेषात् धन्वन्तरिर्भगवान् पात्तु पथ्यात् द्वन्द्वात् भयादृषभो निर्जितात्मा यज्ञश्च लोकादवदाञ्चनान्तात् बालो गणात् क्रोधवशादहीन्द्रः द्वयपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणप्रमादात् कलकिः कलेः कालमलात् प्रभातो धर्मावरायो कृतावतारः मां केशवो गदया प्रातरभ्याद् गोविन्दः आशङ्गममात्तवेणुः नारायणः प्राण उदात्तशक्तिर्मध्यन्दिने विष्णुररीन्द्रपाणिः देवो प्राह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे हृजिकेर्ष उदार्तरात्रे निशीथ एकोऽवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोषिधरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानलतिग्मनेमि भ्रमत्समन्ताद् भगवत्प्रयुक्तं दन्तग्ध्यदन्तग्ध्यऋषेण्यमाशु कक्ष्यं यथावात सखो हुताशः गदे शनिस्पर्श निवस्फुलिङ्गे निस्पिण्ढि निस्पिण्ढजितप्रियासि कूष्माण्डवेनायकयक्षरक्षो भूतग्रहाश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमतप्रेतमात्री पिशाच विप्रग्रहो घोरदृष्टीन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वमतिग्मधारा शिवरारिसैन्य मीशप्रयुक्तो मम छिन्धि छिन्धि चक्षुंसि चर्मं छन्द चन्द्रछादै द्विषामघोनां हरपापचक्षुषां यन्नो भयं गृहेभ्योद्भूतिकेभ्यो नृभ्य एव च सरीसृपेभ्यो नष्टृभ्यो भूतेभ्यो होभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रियान्तु संक्षेम सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोभश्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यो विश्वक्सेनः स्वनामभिः सर्वापदिभ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रियमनः प्राण पातु पार्षदभूषणाः यथा हि भगवानेव वस्तुतः शतसच्चयत् सत्येनानिनः सर्वे यान्तु नाशमुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या तत्ते शक्तिः स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षोर्ध्वमदः समन्तादन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः भगवन्निदमाख्यातं वर्मनारायणात्मकं विशेष्यञ्जसागेन दंशितो सूर्योथपान् एतद्धार्यमाणस्तो यं यं पश्यति चक्षुषा पदावासं स्पर्शेत् सद्यः साद्वशात्स विमुच्यते न कुतश्चिद् भयं तस्य विद्यां धारयतो भवेत् राजदस्सुगृहादभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयान् द्विजः योगधारणया स्वाङ्गं जहौ सौमर्धन्मनीं तस्योपरि विमानेन गन्धर्वोऽवतरेकदा ययो चित्ररथस्त्रीर्भिर्मृतो यत्र द्विजक्षयः गगनान्यपतत्सद्यः सयुमानो ह्यवाक्षिराः सवालकिल्यवचनादि दस्थेन्यादाय विस्मितः प्रास्य प्राच्ये सरस्वत्यां स्नात्वा धाम समन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले योधारयति चादृतः तम नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपा च तत्क्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान् श्रीमहामृत्युञ्जय कवचं भैरव उवाच शृणुष्व परमेशानि कवचं मनमुखोदितं महामृत्युञ्जयस्यास्य न देयं परमाद्भुतं यं धृत्वा यं पठित्वा च श्रुत्वा च कवचोत्तमं त्रैलोक्याधिपतिर्भूत्वा सुखितोऽस्मि महेश्वरी तदेव वर्णयिष्यामि तौ प्रीत्या वरानने
तथामि परमं तत्त्वं न दातव्यं दुरात्मने। ओम अस्य श्री महामृत्युंजय कवचस्य श्री भैरवऋषिः गायत्री छन्दः श्री महामृत्युंजयो महारुद्रो देवता। ओम बीजं जों शक्तिः सह कीलकं हौमिति तत्त्वं चतुर्वर्ग साधने मृत्युंजय कवच पाठे विनियोगः। ओम चंद्रमंडलमध्यस्थं रुद्रं भाले विचिन्त्यतं तत्रस्थं चिन्तयेत् साध्यं मृत्युं प्राप्तोऽपि जीवति। ओम जों सह हौं शिरः पातु देवो मृत्युंजयो मम। ओम श्रीं शिवो ललाटं मे। ओम हौं भ्रुवौ सदाशिवः। नीलकण्ठोऽवता नेत्रे कपर्दीमेवताच्युति त्रिलोचनोऽवताद्गण्डौ नासां मे त्रिपुरान्तकः। मुखं पीयूषघटभृदोष्ठौ मे कृत्तिकाम्बरः। हनुं मे हाटकेशनो मुखं बटुकभैरवः। कन्धरां कालमथनो गलं गणप्रियोऽवतु स्कन्धौ स्कन्दपिता पातु हस्तौ मे गिरिशोऽवतु। नखान् मे गिरिजानाथः पायादङ्गुलिसंयुतान् स्तनौ तारापतिः पातु वक्ष्यः पशुपतिर्मम। कुक्षिं कुबेरवरदः पार्श्वो मे मार्शासनः। शर्वः पातु तथा नाभिं शूलीपृष्ठं ममावतु। शिश्नं मे शङ्करः पातु गुह्यं गुह्यकवल्लभः। कटिमकालान्तकः पाया दूरो मेन्धकघातकः। जागरूको वताज्ञानो जङ्घे मे कालभैरवः। गुल्पोपायाज्जटाधारी पादौ मृत्युञ्जयोऽवतु। पादादिमूर्धपर्यन्तमघोरः पातु मे सदा। शिरसः पादपर्यन्तं सद्यो जातो ममावतु। रक्षाहीनं नामहीनं वपुः पात्वमृतेश्वरः। पूर्वे बलविकर्णौ दक्षिणे कालशासनः। पश्चिमे पार्वतीनाथो युत्तरे मां मनोन्मनः। ऐशान्यामीश्वरः पायाद्दाग्नेयामग्निलोचनः। नैऋत्यां शम्बरव्यानां वायव्यां वायुवाहनः। ऊर्ध्वे बलप्रथमतनः पाताले परमेश्वरः। दक्षदिक्षु सदा पातो महामृत्युञ्जयश्च माम्। रणे राजकुले द्योते विषमे प्राणसंशये पायाद् ओं जों महारुद्रो देवदेवो दशाक्षरः। प्रभाते पातु मां ब्रह्मा मध्याह्ने भैरवोऽवतु। सायं सर्वेश्वरः पातु निशायां नित्यचेतनः। अर्धरात्रे महादेवो निशान्ते मां महोमयः। सर्वदा सर्वतः पातु ओं जों सह हौं मृत्युञ्जयः। इतीदं कवचं पुण्यं त्रिषु लोकेषु दुर्लभम्। सर्वमन्त्रमयं गुह्यं सर्वतन्त्रेषु गोपितं। पुण्यं पुण्यप्रदं दिव्यं देवदेवादिदेवतं। य इदं च पठेन मन्त्रे कवचं वार्चयेत् ततः तस्य हस्ते महादेवी त्र्यम्बकास्याष्टसिद्धयः। रणे धृत्वा चरेद्दुद्धं हत्वा शत्रून् जयं लभेत्। जयं कृत्वा गृहं देवी सम्प्राप्स्यति सुखी पुनः। महाभगे महारोगे महामारे भये तथा दुर्भिक्षे शत्रुसंहारे पठेत् कवचमादरा। सर्वतत्प्रशमं याति मृत्युञ्जय प्रसादतः। धनं पुत्रान् सुखं लक्ष्मीमारोग्यं सर्वसम्पदः। प्राप्नोति साधकः सद्यो देवि सत्यं न संशयः। इतीदं कवचं पुण्यं महामृत्युञ्जयस्य तु गोप्यं सिद्धिप्रदं गुह्यं गोपनीयं स्वयोनिव। व्यासकृतं श्रीपितृस्तोत्रं जाबालिरुवाच गुरून् वद महाभाग वेदव्यास जगद्गुरो। गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरुः श्रेयान् ज्येष्ठभ्राता पितामहः। श्वशुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठः कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा। पितुः स्वसा जनन्याश्च श्वशा गुरुजनः स्मृताः। पत्न्यः पितामहादीनां तथैव गुरवः स्मृताः। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रियं ते सर्वदेवताः। पिता यस्य क्वचिद्दृष्टो न तस्य कश्चित् गतिः। जपो दानं तपो होमः स्नानं तीर्थक्रियाविधिः। वृथैव तस्य सर्वाणि कर्माण्यन्यानि कानिचित्। करोति सर्वदेवेशं पितरं चानुतप्ययः। अनुतापः पितुस्तेब्रं विषं दहति यं सुतं। जपादि विफलं तत्र दग्धशिप्तुप्तबीजवत्। पित्रर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः। तेनानुमतोऽप्येवं कुर्वन्नेवावसीदति। यतनात्तो पितरं यस्तु कियत् पुण्यं च कारयेत् सतत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयः। शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं।
नाभिपदमोद्भवो येन तुष्टाव पितरं सतं ब्रह्मोवाच ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रेताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदाशुतोषाय शिवरूपाय ते नमः सदापराधक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होम जपादीयस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्राणमस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदमस्तोत्रं पितुः पुण्यं यः पठेत् प्रियतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वयज्ञादिवचितं नानापकर्म कृत्वापि यः स्तौति पितरं सुतः स ध्रुवं प्राविधायेव प्रायश्चित्तं सुखी भवेत् पितुः प्रीतिकरो नित्यं सर्वकर्माण्यथार्हति।